न रुद्रो रुद्रमर्चयेत् न्यासपूर्वकं जपहोमार्चनाभिषेकविधिं व्याख्यास्यामः या ते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुवाशन्तमया गिरिशन्ताभिचाकसीः शिखायै नमः अस्मिन्महत्यर्नवीं तरिक्षे भवाधि तेषागुं सहस्रयोजने वधन्वानि तन्मसि शिरसे नमः सहस्राणि सहस्रशो ये रुद्राधिभूम्यां तेषागुं सहस्रयोजने वधन्वानि तन्मसि ललाटाय नमः हगुंसस्सुचिषद्वसुरन्तरिक्षसद्धोता वेदिषदतिथिद्युरोणसत् ऋषद्वरसदृता सद्योमसदब्जा गोजा अर्तजा अद्रिजा ऋतं बृहत् भ्रुवोर्मध्याय नमः त्रयम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान्मृत्योर्मुक्षीयवामृतात् नेत्राभ्यां नमः नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सूर्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च कर्णाभ्यां नमः मानस्तोकेतनये मान आयुषिमानो गोषुमानो अश्वेषुरीरिषः वीरान्मानो रुद्रभामितो वधिर्हविष्मन्तो नमसा विधेमते नासिकायै नमः अवतत्यधनुस्त्वगुं सहस्राक्षसितेषुधे निशीर्य शल्यानां मुखा शिवो न सुमना भव मुखाय नमः नीलग्रीवाश्चितिकण्ठाः शर्वा अधः क्षमाचराः तेषागुं सहस्रयोजने वधन्वानि तन्मसि कण्ठाय नमः नीलग्रीवाश्चितिकण्ठादिवगुं रुद्रा उपश्रिताः तेषागुं सहस्रयोजने वधन्वानि तन्मसि उपकण्ठाय नमः नमस्ते अस्त्वायुधायानातताय धृष्टवेः उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने बाहुभ्यां नमः याते हेतिर्मीढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा उपबाहुभ्यां नमः परिणो रुद्रस्य हेतिर्वृणक्तु परित्वेषस्य दुर्मतिरघायोः अवस्थिरामघवद्भ्यस्तनुष्वमेध्वस्तोकायतनयाय मृडया मणिबन्धाभ्यां नमः ये तीर्थानि प्रचरन्ति श्रुकावन्तो निशङ्गिणः तेषागुं सहस्रयोजने वधन्वानि तन्मसि हस्ताभ्यां नमः सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनातिभवे भवस्वमां भवोद्भवाय नमः अङ्गुष्ठाभ्यां नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः तर्जनीभ्यां नमः अघोरेभ्यो थघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्तेऽस्तु रुद्ररूपेभ्यः मध्यमाभ्यां नमः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रप्रचोदयात् अनामिकाभ्यां नमः ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवों कनिष्ठिकाभ्यां नमः नमो वक्किरिकेभ्यो देवानागं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नम आनिर्हतेभ्यो नम आमीवत्केभ्यः हृदयाय नमः नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः पृष्ठाय नमः नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः कक्षाभ्यां नमः नमो हिरण्यवाहवेशेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः पार्श्वाभ्यां नमः विद्यं धनुःकपर्दिनो विशल्यो बाणवागुमुता अनेशन्नशेषव आभुरस्य निषङ्गतिः जठराय नमः हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् सदाधारपृथिवीं द्यामुते मां कस्मै देवाय हविषा विधेम नाभ्यै नमः मीढुष्टमशिवतमशिवो न सुमना भव परमे वृक्ष आयुधं निधाय कृत्तिं वसान आचर पिनाकं बिभ्रताकहि कक्ष्ये नमः ये भूतानामधिपतयो विशिखासक्कपर्दिनः तेषागुं सहस्रयोजने वधन्वानि तन्मसि गुह्याय नमः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् तेषागुं सहस्रयोजने वधन्वानि तन्मसि अण्डाभ्यां नमः सशिरा जातवेदाः अक्षरं परमं पदं वेदानागुं शिरसि माता आयुष्मन्तं करोतु माम् अपानाय नमः
मानो महान्तमुतमानो अर्भकं मानभुक्षन्तमुतमानभुक्षितं मानो वधि पितरं मोतमातरं प्रियामानस्तनुवो रुद्ररीरिषः ऊरुभ्यां नमः एष ते रुद्रभागस्थं जुषस्वतेनावशेन परो मूयवतोतीह्यवततधन्वापिनाकहस्तकृत्तिवासाः जानुभ्यां नमः सगुं सृष्टजित्स्वमपाबाहुशर्झूर्ध्वधन्वा प्रतिहिताभिरस्ताः बृहस्पते परिदीया रथेन रक्षोहामित्रागुम् अपबाधमानः जङ्घाभ्यां नमः विश्वं भुवनं चित्रं बहुधा जातं याजमानं च यत् सर्वो ह्येषरुद्रस्तस्मै रुद्राय नमो अस्तु गुल्भाभ्यां नमः ये पथां पतिरक्षय ऐलभृदाय व्युदः तेषागुं सहस्रयोजने वधन्वानि तन्मसि पादाभ्यां नमः अध्यवोचदधिभक्ता प्रथमो दैव्योऽभिषक् अहीगुश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः कवचायुहुं नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च उपकवचायुहुं नमो अस्तु नीलग्रीवाय सहस्राक्षाय बीढुषेः अथो य अस्य सत्त्वारोहं तेभ्यो कर्म नमः तृतीयनेत्राय नमः प्रमुञ्चधन्वनस्त्वमुभयो रात्रियोर्यां याश्च ते हस्त इषवपराता भगवो वप अस्त्राय फटु य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागुं सहस्रयोजने वधन्वानि तन्मसि इति दिग्बन्धः ॐ नमो भगवते रुद्रायेति नमस्कारं न्यसेत् ॐ मूर्ध्ने नमः नं नासिकायै नमः ॐ ललाटाय नमः भं मुखाय नमः गं कण्ठाय नमः वं हृदयाय नमः तें दक्षिणहस्ताय नमः रुं वामहस्ताय नमः द्राम्नाभ्यै नमः यं पादाभ्यां नमः सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनातिभवे भवस्वमां भवोद्भवाय नमः पादाभ्यां नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः ऊरुमध्यमाभ्यां नमः अघोरेभ्यो थघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः हृदयाय नमः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रप्रचोदयात् मुखाय नमः ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवों मूर्ध्ने नमः